उत्थितते च प्रक्षितते च नमो वह्निकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वतेभ्यो नम आनिर्हतेभ्यो नम आमीवह्येभ्यः द्रापे अन्धसस्पते दरिद्रण्णीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोमो येषां किञ्चनाममत् या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने शरद्वीराय प्रवरामये मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते जक्षं च योश्यमरुणाय चे पिता तदश्याम तव रुद्रप्रणीतौ मानो।